सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्त प्रीत्यात्मवीर्यमविचार्य मृगीमृगेन्द्रम् नाभ्येति किं निजशिशोः परिपालनार्थम्। ॐ ह्रीं अर्हं नमो अनन्तो हि जिनाणं झ्रौं झ्रौं स्वाहा। ॐ ह्रीं श्रीं क्लीं क्रौं सर्वसङ्कटनिवारकेभ्यः सुपार्श्वयक्षेभ्यो नमः स्वाहा। सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्त प्रीत्यात्मवीर्यमविचार्य मृगीमृगेन्द्रम् नाभ्येति किं निजशिशोः परिपालनार्थम्। ॐ ह्रीं अर्हं नमो अनन्तो हि जिनाणं झ्रौं झ्रौं स्वाहा। ॐ ह्रीं श्रीं क्लीं क्रौं सर्वसङ्कटनिवारकेभ्यः सुपार्श्वयक्षेभ्यो नमः स्वाहा। सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्त प्रीत्यात्मवीर्यमविचार्य मृगीमृगेन्द्रम् नाभ्येति किं निजशिशोः परिपालनार्थम्। ॐ ह्रीं अर्हं नमो अनन्तो हि जिनाणं झ्रौं झ्रौं स्वाहा। ॐ ह्रीं श्रीं क्लीं क्रौं सर्वसङ्कटनिवारकेभ्यः सुपार्श्वयक्षेभ्यो नमः स्वाहा। सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्त प्रीत्यात्मवीर्यमविचार्य मृगीमृगेन्द्रम् नाभ्येति किं निजशिशोः परिपालनार्थम्। ॐ ह्रीं अर्हं नमो अनन्तो हि जिनाणं झ्रौं झ्रौं स्वाहा। ॐ ह्रीं श्रीं क्लीं क्रौं सर्वसङ्कटनिवारकेभ्यः सुपार्श्वयक्षेभ्यो नमः स्वाहा। सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्त प्रीत्यात्मवीर्यमविचार्य मृगीमृगेन्द्रम् नाभ्येति किं निजशिशोः परिपालनार्थम्। ॐ ह्रीं अर्हं नमो अनन्तो हि जिनाणं झ्रौं झ्रौं स्वाहा। ॐ ह्रीं श्रीं क्लीं क्रौं सर्वसङ्कटनिवारकेभ्यः सुपार्श्वयक्षेभ्यो नमः स्वाहा। सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्त प्रीत्यात्मवीर्यमविचार्य मृगीमृगेन्द्रम् नाभ्येति किं निजशिशोः परिपालनार्थम्। ॐ ह्रीं अर्हं नमो अनन्तो हि जिनाणं झ्रौं झ्रौं स्वाहा। ॐ ह्रीं श्रीं क्लीं क्रौं सर्वसङ्कटनिवारकेभ्यः सुपार्श्वयक्षेभ्यो नमः स्वाहा। सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि
गतशक्तिरपि प्रवृत्त प्रीत्यात्मवीर्यमविचार्य मृगीमृगेन्द्रम् नाभ्येति किं निजशिशो परिपालनार्थम्। ॐ ह्रीं अर्हं नमो अनन्तो हि जिनाणं झ्रौं झ्रौं स्वाहा। ॐ ह्रीं श्रीं क्लीं क्रौं सर्वसङ्कटनिवारकेभ्यः सुपार्श्वयक्षेभ्यो नमः स्वाहा। सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्त प्रीत्यात्मवीर्यमविचार्य मृगीमृगेन्द्रम् नाभ्येति किं निजशिशो परिपालनार्थम्। ॐ ह्रीं अर्हं नमो अनन्तो हि जिनाणं झ्रौं झ्रौं स्वाहा। ॐ ह्रीं श्रीं क्लीं क्रौं सर्वसङ्कटनिवारकेभ्यः सुपार्श्वयक्षेभ्यो नमः स्वाहा। सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्त प्रीत्यात्मवीर्यमविचार्य मृगीमृगेन्द्रम् नाभ्येति किं निजशिशो परिपालनार्थम्। ॐ ह्रीं अर्हं नमो अनन्तो हि जिनाणं झ्रौं झ्रौं स्वाहा। ॐ ह्रीं श्रीं क्लीं क्रौं सर्वसङ्कटनिवारकेभ्यः सुपार्श्वयक्षेभ्यो नमः स्वाहा। सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्त प्रीत्यात्मवीर्यमविचार्य मृगीमृगेन्द्रम् नाभ्येति किं निजशिशो परिपालनार्थम्। ॐ ह्रीं अर्हं नमो अनन्तो हि जिनाणं झ्रौं झ्रौं स्वाहा। ॐ ह्रीं श्रीं क्लीं क्रौं सर्वसङ्कटनिवारकेभ्यः सुपार्श्वयक्षेभ्यो नमः स्वाहा। सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्त प्रीत्यात्मवीर्यमविचार्य मृगीमृगेन्द्रम् नाभ्येति किं निजशिशो परिपालनार्थम्। ॐ ह्रीं अर्हं नमो अनन्तो हि जिनाणं झ्रौं झ्रौं स्वाहा। ॐ ह्रीं श्रीं क्लीं क्रौं सर्वसङ्कटनिवारकेभ्यः सुपार्श्वयक्षेभ्यो नमः स्वाहा। सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्त प्रीत्यात्मवीर्यमविचार्य मृगीमृगेन्द्रम् नाभ्येति किं निजशिशो परिपालनार्थम्। ॐ ह्रीं अर्हं नमो अनन्तो हि जिनाणं झ्रौं झ्रौं स्वाहा। ॐ ह्रीं श्रीं क्लीं क्रौं सर्वसङ्कटनिवारकेभ्यः सुपार्श्वयक्षेभ्यो नमः स्वाहा। सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्त प्रीत्यात्मवीर्यमविचार्य मृगीमृगेन्द्रम् नाभ्येति किं निजशिशो
परिपालनार्थम्। ॐ ह्रीं अर्हं नमो अनन्तो हि जिनाणं ज्रौं ज्रौं स्वाहा। ॐ ह्रीं श्रीं क्लीं क्रौं सर्वसङ्कटनिवारकेभ्यः सुपार्श्वयक्षेभ्यो नमः स्वाहा। सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्त प्रीत्यात्मवीर्यमविचार्य मृगीमृगेन्द्रम् नाभ्येति किं निजशिशोः परिपालनार्थम्। ॐ ह्रीं अर्हं नमो अनन्तो हि जिनाणं ज्रौं ज्रौं स्वाहा। ॐ ह्रीं श्रीं क्लीं क्रौं सर्वसङ्कटनिवारकेभ्यः सुपार्श्वयक्षेभ्यो नमः स्वाहा। सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्त प्रीत्यात्मवीर्यमविचार्य मृगीमृगेन्द्रम् नाभ्येति किं निजशिशोः परिपालनार्थम्। ॐ ह्रीं अर्हं नमो अनन्तो हि जिनाणं ज्रौं ज्रौं स्वाहा। ॐ ह्रीं श्रीं क्लीं क्रौं सर्वसङ्कटनिवारकेभ्यः सुपार्श्वयक्षेभ्यो नमः स्वाहा। सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्त प्रीत्यात्मवीर्यमविचार्य मृगीमृगेन्द्रम् नाभ्येति किं निजशिशोः परिपालनार्थम्। ॐ ह्रीं अर्हं नमो अनन्तो हि जिनाणं ज्रौं ज्रौं स्वाहा। ॐ ह्रीं श्रीं क्लीं क्रौं सर्वसङ्कटनिवारकेभ्यः सुपार्श्वयक्षेभ्यो नमः स्वाहा। सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्त प्रीत्यात्मवीर्यमविचार्य मृगीमृगेन्द्रम् नाभ्येति किं निजशिशोः परिपालनार्थम्। ॐ ह्रीं अर्हं नमो अनन्तो हि जिनाणं ज्रौं ज्रौं स्वाहा। ॐ ह्रीं श्रीं क्लीं क्रौं सर्वसङ्कटनिवारकेभ्यः सुपार्श्वयक्षेभ्यो नमः स्वाहा। सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्त प्रीत्यात्मवीर्यमविचार्य मृगीमृगेन्द्रम् नाभ्येति किं निजशिशोः परिपालनार्थम्। ॐ ह्रीं अर्हं नमो अनन्तो हि जिनाणं ज्रौं ज्रौं स्वाहा। ॐ ह्रीं श्रीं क्लीं क्रौं सर्वसङ्कटनिवारकेभ्यः सुपार्श्वयक्षेभ्यो नमः स्वाहा। सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्त प्रीत्यात्मवीर्यमविचार्य मृगीमृगेन्द्रम् नाभ्येति किं निजशिशोः परिपालनार्थम्। ॐ ह्रीं अर्हं नमो अनन्तो हि जिनाणं ज्रौं ज्रौं स्वाहा।
ॐ ह्रीं श्रीं क्लीं क्रौं सर्वसङ्कटनिवारकेभ्यः सुपार्श्वयक्षेभ्यो नमः स्वाहा। सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्त प्रीत्यात्मवीर्यमविचार्य मृगीमृगेन्द्रम् नाभ्येति किं निजशिशोः परिपालनार्थम्। ॐ ह्रीं अर्हं नमो अनन्तो हि जिनाणं झ्रौं झ्रौं स्वाहा। ॐ ह्रीं श्रीं क्लीं क्रौं सर्वसङ्कटनिवारकेभ्यः सुपार्श्वयक्षेभ्यो नमः स्वाहा। सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्त प्रीत्यात्मवीर्यमविचार्य मृगीमृगेन्द्रम् नाभ्येति किं निजशिशोः परिपालनार्थम्। ॐ ह्रीं अर्हं नमो अनन्तो हि जिनाणं झ्रौं झ्रौं स्वाहा। ॐ ह्रीं श्रीं क्लीं क्रौं सर्वसङ्कटनिवारकेभ्यः सुपार्श्वयक्षेभ्यो नमः स्वाहा। सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्त प्रीत्यात्मवीर्यमविचार्य मृगीमृगेन्द्रम् नाभ्येति किं निजशिशोः परिपालनार्थम्। ॐ ह्रीं अर्हं नमो अनन्तो हि जिनाणं झ्रौं झ्रौं स्वाहा। ॐ ह्रीं श्रीं क्लीं क्रौं सर्वसङ्कटनिवारकेभ्यः सुपार्श्वयक्षेभ्यो नमः स्वाहा। सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्त प्रीत्यात्मवीर्यमविचार्य मृगीमृगेन्द्रम् नाभ्येति किं निजशिशोः परिपालनार्थम्। ॐ ह्रीं अर्हं नमो अनन्तो हि जिनाणं झ्रौं झ्रौं स्वाहा। ॐ ह्रीं श्रीं क्लीं क्रौं सर्वसङ्कटनिवारकेभ्यः सुपार्श्वयक्षेभ्यो नमः स्वाहा। सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्त प्रीत्यात्मवीर्यमविचार्य मृगीमृगेन्द्रम् नाभ्येति किं निजशिशोः परिपालनार्थम्। ॐ ह्रीं अर्हं नमो अनन्तो हि जिनाणं झ्रौं झ्रौं स्वाहा। ॐ ह्रीं श्रीं क्लीं क्रौं सर्वसङ्कटनिवारकेभ्यः सुपार्श्वयक्षेभ्यो नमः स्वाहा। सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्त प्रीत्यात्मवीर्यमविचार्य मृगीमृगेन्द्रम् नाभ्येति किं निजशिशोः परिपालनार्थम्। ॐ ह्रीं अर्हं नमो अनन्तो हि जिनाणं झ्रौं झ्रौं स्वाहा। ॐ ह्रीं श्रीं क्लीं क्रौं सर्वसङ्कटनिवारकेभ्यः सुपार्श्वयक्षेभ्यो नमः स्वाहा।
सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्त प्रीत्यात्मवीर्यमविचार्य मृगीमृगेन्द्रम् नाभ्येति किं निजशिशोः परिपालनार्थम्। ॐ ह्रीं अर्हं नमो अनन्तो हि जिनाणं झ्रौं झ्रौं स्वाहा। ॐ ह्रीं श्रीं क्लीं क्रौं सर्वसङ्कटनिवारकेभ्यः सुपार्श्वयक्षेभ्यो नमः स्वाहा। सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्त प्रीत्यात्मवीर्यमविचार्य मृगीमृगेन्द्रम् नाभ्येति किं निजशिशोः परिपालनार्थम्। ॐ ह्रीं अर्हं नमो अनन्तो हि जिनाणं झ्रौं झ्रौं स्वाहा। ॐ ह्रीं श्रीं क्लीं क्रौं सर्वसङ्कटनिवारकेभ्यः सुपार्श्वयक्षेभ्यो नमः स्वाहा।